जराय च नमस्ते क्रियाय सेभ्याय नमः ऊर्म्याय च वत्सन्याय च नमः स्रोतस्याय दीप्याय च नमः ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय च नमः मध्यमाय च वकल्भाय च नमः जगन्याय च बुद्ध्याय च नमः स्वाभ्याय वधर्याय च नमः यम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमः वन्याय च गड्याय च नमः स्रवाय च प्रतिस्रवाय च नमः हर्षेनाय श्रोधाय च नमः सूराय च वपिन्धते च नमः वर्मणे च वरोधने च नमः बिल्मने च कवचने च नमः सुदासेनाय च नमो दन्तव्याय हरण्याय च नमो दुष्टवे च प्रमृथाय च नमो दूताय च प्रहिताय च नमो ऋषङ्गिणे च श्रुतिमते च नमः श्रेष्ठेषवे च इधने च नमः स्वायुधाय सन्मने च नमः सुच्चाय च भत्याय च नमः काट्याय च नीप्याय च नमः सूच्याय सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय च भट्याय च नमः वृक्षाय च वृक्षाय च नमः मेघ्याय च विद्युच्चाय च नमः जैत्रजाय च धप्याय च नमः अवात्याय च रेष्मयाय च नमः वास्तव्याय च वास्तवाय च ओम हर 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 नमः शोभरू ऊदरे नमः सोमाय रुद्राय नमः ताम्राय रुणाय नमः ओदमनु नमः संगाय रुद्राय भीमाय नमः अग्रे वधाय दूरे वधाय नमः वन्द्रे जनयसे च नमः वृक्षेभ्यो ऋकेशेभ्यो नमः ताराय नमः शंभवे च मयोभवे च नमः शंकराय महेश्वराय नमः शिवाय शिवतराय च नमः तीर्याय गोल्याय नमः अपार्याय